श्रीमद्वाकण युद्धकांडम अष्टवीतम सर्ग महोदरे तो निहते महोदरे तो निहते महापो महाबल सुग्रीवेण समीक्षा थ्रोधा संरक्तलोचन

स राक्षसः वानराणासु समृद्धः रब्धः पार्श्वं केशान् सिदाक्षिपत तेर्दिता वा बाणवर्षेण महा पार्श्वेन सर्वे बभूवुर्गत चेतसः निशम्य बलमुद्विग्नं अंगदौ राक्षसाद्dit अ राक्षसारदितं वेगं चक्रे महावेगः समुद्र इव पर्वसु आयसं परिगं गृह्य समप्रभं ससरे वानरश्रेष्ठो महापार्श्वे न्यपातयत् सतुतेन प्रारेण महापार्श्वो निचेतनः विचेतनः ससूत स्यन्दनात् स्यन्दनात् माश् आपतद्भुवि तस्य तस्य क्षराजस्तेजस्वी नीलाञ्जनच्चयोपमः निष्पत्य सुमहावीर्यः स्वयूतान् मेघसन्निभान् प्रगृह्य गिरिशृङ्गाभां क्रुद्धस्य विपुलां शिलाम् अश्वा जगान सरसा भुहूर्ताल्ब्धसंज्ञास्तु संज्ञस्तु महापार्श्व महाबल अङ्गदं बहुबीर्बाणैर्भूयस्थं प्रत्यविद्यत जामबवन्तं त्रिबिर्बानै राजगान स्तनान्तरे वृक्षराजं गवाक्षम च जगान बहुविश्वरैहि गवाक्षम जाम्बवन्तं च सदृष्ट्वा शरपीडितौ जग्रह परिगम् गोरं मङ्गद क्रोधमूच्छित तस्यांगत सरोशाक्षो राक्षसस्य तमाप्त तमाशयम् दुरस्थित परिगम रविश्मि सम्रभम द्वाभ्यांबुजाभ्या संगृह्य भ्रमय्वाच वेगव महापाश्व महापाश्व चिक्षेप वधात वालीन सुत बलवतः परिगस्तस्य रक्षसः परिगस्त रक्षस धनुष सशरम हस्ता क्षिस्त्राण तं समासाद्य वेगेन वालिपुत्रः प्रतापवान् तलेनाभ्यहन क्रुद्धः कर्णमूले सकुण्डले स तु क्रुद्धो महावेगो महापाश्व महाद्युतिः करेणैकेन जग्राह सुमहान्तं परश्वधं तं तैल द्योतं तं तैल दौतं ैलदौतं विमलं शैलसारमयं दृढं राक्षसः परमक्रुद्धो बालिपुत्रेण्यपातयत् तेन वा मांसफलके भृशं प्रत्यवतितं पातितं तेन वायां सफलके भृशं प्रत्यव अङ्गदो मोक्षयामास सरोष स सवीरो वज्र संकाशम अंगदो मुष्टिमात्मना सर्वतय सुसंक्रुद्धः पितुस्तुल्य पराक्रमः राक्षसस्य स्तनाम् व्याशो सनाभ्याशे मर्मज्ञो हृदयं प्रति इन्द्रशनि इं, समर्थ समस्पर्शम् समुष्टिं विन्यपातयत् तेन तस्य निपातेन राक्षसस्य महामृदे पफाल हृदयं चास्य स पपात हतो भुवि तस्मिन् विनिहते भूमौ तत्सैन्यं सम्प्रचुक्षुभे अव अभवत् च महान् क्रोधः समरे रावणस्य तु वानराणां प्रहृष्टानां सिंहनादस् सुपुष्कलः सुपुष्कलः स्फोटयन्निव शब्देन लङ्कां साठल गोपुरां सहेन्द्रेण सहेन्द्रेणेव देवानां नादसमभवन् मान् अथेन्द्र शत्रु त्रितशालायानाद्वा सरोषम युधि राक्षसेन्द्र पुनः युद्धाभिमुखो वतस्थे इत्याशे श्रीमद् रामायणे वाल्मीकिये आदि काव्ये युद्धकांडे अष्टनवतितमः सर्गः